ब्रह्म वैवर्त पुराणम श्री कृष्ण जन्म खंडः त्रिंशदधिक शततमोऽध्यायः नारायणाज्ञया नारदेन सृंजय कन्याया पाणिग्रहणम् सनत्कुमारेण स्त्री प्रेम मग्नाय नारदाय कृत सद्बोधपूर्वक कृष्णमन्त्रोपदेशः तपसे गतं नारदं प्रति कृष्णध्याननिरूपणात्मकं शिवस्य वचनम्। नारद उवाच सर्वं श्रुतं महाभाग नारशेषमभीप्सितम् किमपूर्वपुराणं च ब्रह्मवैवर्तमिष्टदम् अधुना किं करिष्यामि तन्मां ब्रूहि जगद्गुरो आज्ञां कुरु तपस्यां च कर्तयामि हिमालयम्। नारायण उवाच उवबर्हण गन्धर्दः पञ्चशत्कामिनीपतिः जन्मान्तरे भवानासेत् अधुना ब्रह्मपुत्रकः तास्वेका च सती रम्या तपसा शङ्करं परम् आराध्य च वरं लेभे वञ्चितं नारदं पतिं सा च सृञ्जय कन्या च स्वर्णष्टिविसहोदरा तां विवाहं कुरुष्वेति शङ्कराज्ञा कथं वृथा। सुन्दरी सुन्दरीष्वेवं कोमलां कमलकलां प्रतिव्रतां महाभगां रम्यां सुप्रियवदिनीं कामुकीं कमनीयां च शश्वत्सुस्थिरयौवनां विधात्रा लिखितं कर्म प्रक्तनं केन वार्यते। नाभुक्तं क्षीयते कर्म कल्पकोटिशतैरपि अवश्यमेव भोक्तव्यं कृतं शुभाशुभम्। सुत उवाच नारायण वच श्रुत्वा हृदयेन विधूयता प्रणम्य प्रययौ शीघ्रं नारद सृञ्जयालयम्। शौनक उवाच अहो सुत महाभाग श्रुतं किं परमद्भुतं किमपूर्वं रहस्यं च सरसं च पुरातनम् अधुना श्रोतुमिच्छामि विवाहं नारदस्य च अतीन्द्रियस्य च मुनेर् ब्रह्मपुत्रस्य साम्प्रतम्। सुत उवाच नारदो मूढरूपश्च दृष्ट्वा सृञ्जय कन्यका तपस्विनी महाभागां विष्णुव्रतपरायणां ययो ब्रह्म सभां रम्यां सर्वदेवैः समावृतां प्रणम्य पितरं शान्तः सर्वं तत्त्वमुवाचतम्। ब्रह्मा प्रहृष्टवदनः श्रुत्वा वार्तां शुभवः तपस्विनं च पुत्रं च सम्प्राप्य जगतां पतिः रत्ननिर्माणयानेन सार्धं देवैः शुभेक्षणे
पुत्रं कृत्वा च पुरतो ययो सृञ्जय मन्दिरम्। तच्छ्रुत्वा सृञ्जयो राजा रत्नभूषण भूषिताम्। गृहीत्वा कन्यकां रम्यां नारदाय ददौ मुदा। सर्वस्वं दक्षिणां दत्त्वा मणिमुक्ताधिकं तथा। पुटाञ्जलियुतो भूत्वा परिहारे चकारसः। कन्यां समर्प्य ब्रह्माणं राजा च योगिनां वरः। प्ररोद भृशमुच्चैश्च वत्से वत्स इति ऋतम्। क्वयासि त्यक्त्वा मद्देहं शून्यं कमललोचने। अहं यामि वनं घोरं त्वां त्यक्त्वा जीवितो मृतः। प्रणम्य पितरं कन्या रुदन्तं मातरं तथा। रुदतीं तां रुदन्ति साप्यारुरोह रथं विधेः। गृहीत्वा च सभार्यं च पुत्रं धाता मुदान्वितः। प्रययो ब्रह्मलोकं च देवेन्द्रैर्मुनिभिः सह। ब्राह्मणान् भोजयामास साङ्गे मङ्गलकर्मणि। देवानपि च सिद्धांश वादयामास दुन्दुभिम्। नारदस्तु मुनिश्रेष्ठो बाधित पूर्वकर्मणा। यस्य यत्प्राक्तनं विप्र दुर्लङ्घ्यकेन वार्यते। सुरं ये पुष्पतल्पे च सुगन्धि चन्दनार्चिते। सरे मे रामया सार्ध बुबोधेन दिवानिशम्। एवं कृत्वा विवाहं च विरतो मुनिसत्तमः। उवास ब्रह्मलोकेषु वटमूले मनोहरे। तत्र जगामनग्नश्च प्रज्वलन् ब्रह्म तेजसा। सनत्कुमारो भगवान् साक्षाच्च बालको यथा। सृष्टे पूर्वश्च वयसा यथैव पञ्चहायनः। अयूढोऽनुपणीतश्च वेदसन्ध्याविहीनकः। कृष्णेति मन्त्रं जपति यस्य नारायणो गुरुः। अनन्तकालकल्पं च भ्रातृभिश्च त्रिभिः सह। वैष्णवानामग्रणीषो ज्ञानिनां च गुरुर्गुरुः। आराद्दृष्ट्वा नारादस्तं भ्रातरं च सताम्बरम्। सहसा शिरसा भूमौ दण्डवत् प्रणनामतम्। उवाच नारदं बालः प्रहस्य परमार्थकम्। सनत्कुमार उवाच अये भ्रात किं करोषि कुशलं युवतिपतेः। स्त्रीपुंसोर्वर्धते प्रेम नित्यं तन्नित्यनूतनम्। अर्गलं ज्ञानमार्गस्य भक्तिद्वारकपाटकम्। मोक्षमार्गव्यवहितं चिरं बन्धनकारणम्। गर्भवासस्य बीजं च परं नरककारणम्। पीयूष बुद्ध्यागरलं भुङ्क्ते पापी नराधमः। परं नारायणं त्यक्त्वा यस्यास्ते विषये मनः। सवञ्चितो मायया चामृतं त्यक्त्वा विषं भजेत्।
सर्वेषां कर्म भोगेस्ते कर्मिणामीश्वरं विना वयं विधातु पुत्रश्च सा बुद्धिरिते देहिनां यदि ते नास्ति भोगश्च कथं गन्धर्वजन्म च कथं दासी सुतस्त्वं च मुक्तश्च भक्तसंगतः निर्गच्छ तपसे भ्रातस्त्यज मया मयीं प्रियां सुपुण्ये भारते वर्षे तपसा भज माधवम् स्थिते नारायणे स्वेशे परे स्वपददातरे विषयी विषयान्धश्च वञ्चितो मायया ध्रुवम् गृहाण मम मन्त्रं च कृष्ण इत्यक्षरद्वयं सर्वेषामेव सन्त्राणां सारात्सारं परात्परं सर्वेषु च पुराणेषु वेदेषु च चतुर्षु च धर्मशास्त्रेषु तन्त्रेषु नास्त्येवास्मात्परो मनुः नारायणेन दत्तो मे पुष्करे सूर्यपर्वणि असङ्ख्यकल्पजप्त्वाहं भ्रमामि सर्वपूजितः इत्युक्त्वा स्नापयित्वा तं ददौ तस्मै परं मनुम् दिवानिशं स जपते पूतया मणिमालया तस्मै शुभाशिषं दत्त्वा मन्त्रं च वैष्णवाग्रणीः गोलोकं प्रययो द्रष्टुं भगवन्तं सनातनम् नारदस्तु मनुप्राप्य सर्वसिद्धिप्रदम्बरम् श्रीकृष्णे निश्चलां भक्तिं पूर्वकर्मनिकृन्तनीं त्यक्त्वा मायामयीं भार्यां भारतं तपसेययौ कृतमाला नदीतीरे ददर्श शङ्करं परम् दृष्ट्वा च सहसा मूर्ध्ना प्रणनाम शिवं मुनिः समोवाच जगन्नाथो भक्तं च भक्तवत्सलः महादेव उवाच अहो नारद दृष्ट्वा त्वां प्रसन्नोऽहं स्वतेजसा भक्तानां दर्शनं यत्र सुदीनं तच्चरीरिणाम् अयं हि परमो लाभो देहिनां भक्तसङ्गमः तस्मात् सर्वतीर्थेषु यो ददर्श च वैष्णवाम् अपि प्राप्तो महामन्त्रः सर्वतन्त्र सुदुर्लभः मया दत्तो गणेशाय स्कन्दाय स्वात्मजाय च मह्यं दत्तश्च कृष्णेन गोलोके रासमण्डले ब्रह्मणे चापि धर्माय धर्मो नारायणाय च ब्रह्मा सनत्कुमाराय तुम्यं दत्तश्च तेन वै मन्त्रग्रहणमात्रेण जनो नारायणो भवेत् विचारणं च नास्त्यत्र कालाकालं शुभाशुभं पञ्चलक्ष जपेनैव पुरश्चरणमस्य च ध्यानं च सामवेदोक्तं तेन ध्याये च वैष्णवः ध्यानं च पापदहनं कर्ममूलनिकृन्तनं
कृष्णं नवघनश्यामं किशोरं पीतवाससं शतकोटिन्दुसौन्दर्यं दधानमतुलं परं भूषितं भूषणौघैस्तैरमूल्यरत्ननिर्मितैः चन्दनोक्षित सर्वाङ्गं कौस्तुभेन विराजितम् मयूरपि च चूडं च मालति माल्यमण्डितम् ईषद्दास्य प्रसन्नास्यं नित्योपास्यं शिवादिभिः ध्यानासाध्यं दुराराध्यं निर्गुणं प्रकृते परम् सर्वेषां परमात्मानं भक्तानुग्रह विग्रहं वेदानिर्वचनीयं तवरं सर्वेश्वरं भजे ध्यानेनानेन तं ध्यात्वा भगवन्तं सनातनं भजतं परमानन्दं सत्यं नित्यं परात्परम् इत्युक्त्वा स्वपदं शम्भोर्जगाम परमेश्वरः सम्प्रणम्य जगन्नाथं नारदस्तपसेययो नारद श्रीहरिं स्मृत्वा योगात्यक्त्वा कलेवरम् नीलेन पादपद्मे च पादपद्मार्चिते हरेः इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे उत्तरार्धे नारायणनारदसंवादे नारदविवाहादिप्रकरणं नाम 30 अधिक 100 तमोऽध्यायः।